स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वेशा ॐ ईशा ॐ भैरवडम्बराय स्वाहा इदं नरसिंहाय इदं नमः। ॐ दिव्याय स्वाहा इदं नरसिंहाय इदं नमः। ॐ अच्युताय स्वाहा इदं नरसिंहाय इदं नमः। ॐ कविभाधवाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ अधक्षजाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ अक्षराय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ वनमालिने स्वाहा इदं नरसिंहाय इदं नमः। ॐ वरप्रदाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ विश्वम्भराय स्वाहा इदं नरसिंहाय इदं नमः। ॐ अद्भुताय स्वाहा इदं नरसिंहाय इदं नमः। ॐ भव्याय स्वाहा इदं नरसिंहाय इदं नमः। ॐ श्रीविष्णवे स्वाहा इदं नरसिंहाय इदं नमः। ॐ पुरुषोत्तमाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ अनगस्त्राय स्वाहा इदं नरसिंहाय इदं नमः। ॐ नखस्त्राय स्वाहा इदं नरसिंहाय इदं नमः। ॐ श्रीज्योतिषे स्वाहा इदं नरसिंहाय इदं नमः। ॐ सुरेश्वराय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सहस्रबाहवे स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वज्ञाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वसिद्धिप्रदायकाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ वज्रदंष्टाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ वज्रनखाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ महानन्दाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ परन्तपाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वमन्त्रिगुरुपाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वजन्त्रविदारणाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वजन्त्रात्मकाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ अव्यक्ताय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सुव्यक्ताय स्वाहा इदं नरसिंहाय इदं नमः। ॐ भक्तवत्सलाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ वैशाखशुक्लद्भुताय स्वाहा इदं नरसिंहाय इदं नमः। ॐ शरणागतवत्सलाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ उदारकीर्तये ॐ वैशाखशुक्लद्भुताय ॐ उदारकीर्तये स्वाहा इदं नरसिंहाय इदं नमः। ॐ पुण्यात्मने स्वाहा इदं नरसिंहाय इदं नमः। ॐ महात्मने स्वाहा इदं नरसिंहाय इदं नमः। ॐ चण्डविक्रमाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ वेदत्रय प्रपूज्याय स्वाहा इदं नरसिंहाय इदं नमः। ॐ भगवते स्वाहा इदं नरसिंहाय इदं नमः। ॐ परमेश्वराय स्वाहा इदं नरसिंहाय इदं नमः। ॐ श्रीवत्सङ्काय स्वाहा इदं नरसिंहाय इदं नमः। ॐ श्रीनिवासाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ जगद्व्यापिने स्वाहा इदं नरसिंहाय इदं नमः। ॐ जगन्मायाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ जगत्पालाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ जगन्नाथाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ महाकायाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ दिरूपभृते स्वाहा इदं नरसिंहाय इदं नमः। ॐ परमात्मने स्वाहा इदं नरसिंहाय इदं नमः। ॐ परं ज्योतिषे स्वाहा इदं नरसिंहाय इदं नमः। ॐ निर्गुणाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ नीकेसरिणे स्वाहा इदं नरसिंहाय इदं नमः। ॐ परं दत्ताय स्वाहा इदं नरसिंहाय इदं नमः। ॐ परं धाम्ने स्वाहा इदं नरसिंहाय इदं नमः। ॐ सच्चिदानन्द विग्रहाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ सर्वात्मने स्वाहा इदं नरसिंहाय इदं नमः। ॐ धीराय स्वाहा इदं नरसिंहाय इदं नमः। ॐ प्रह्लाद पालकाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ लक्ष्मी नरसिंहाय स्वाहा इदं नरसिंहाय इदं नमः। ॐ भुः स्वाहा इदं विष्णुविदं नमः। ॐ भुवः स्वाहा इदं अच्युताय इदं नमः। ॐ स स्वाहा इदं नारायण इदं नमः। ॐ भूर्भुवः स स्वाहा इदं अनन्ताय इदं नमः। ফ্যানটা ঘুরাই দে। হ্যাঁ। ফ্যানটা ঘুরাই দে। হ্যাঁ। ফ্যানটা ঘুরাই দে, এই যে চালাই না ফ্যানটা। চালা দিব তাই। যা। এই গরম আবহাওয়া হ্যাঁ। এই যে ঘুরা, আমার দিকে ঘুরা। ওই যে সুইচ আছে, জায়গা সুইচে। আপনি বসে থাকেন। হরে কৃষ্ণ। অথ শ্রী সংকটনাশ লক্ষ্মী নরসিংহ স্তোত্রম। তো শ্রীমৎ শঙ্করাচার্য বিরচিতম। তো এই সংকটনাশ লক্ষ্মী নৃসিংহ স্তোত্র ব্যবহার হয় যখন কেউ খুব অসুস্থ থাকে, তার উদ্দেশ্যে যখন যজ্ঞ করা হয়, তখন সমস্ত সংকট, তার বিভিন্ন রোগ ব্যাধির যে সংকটগুলো রয়েছে, সেইগুলো দূরীভূত করার জন্য এই সংকটনাশন লক্ষ্মী নরসিংহ স্তোত্র ব্যবহৃত হয়। তো শ্রীমৎপয়োনিধি নিকেতন চক্রপাণে ভোগীন্দ্রযোগমনিরঞ্জিত পুণ্যমূর্তে যোগীশ শাশ্বত শরণ্য ভবাব্দিপোত লক্ষ্মী নরসিংহ মম দেহি করাবলম্বম স্বাহা ইদं লক্ষ্মী নরসিংহায় ইদं নমঃ। ఓం బ్రహ్మేంద్ర రుద్ర వరుదర్క కిరీట కోటి సంఘోటితాంఘ్రి కమలామలకాంతికాంతం లక్ష్మీ లషత్కుజ సరోరుహరాజహంస లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం సంసార ఘోర గహనే చరతో మురారే ఆరోగ భీకార మృగ ప్రసరాది తస్య అట్టస్య మత్సర నిదాఘన నిపీడితస్య లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం నరసింహాయదం నమః. ఓం సంసార కూప మతిఘోర మగాధ మూలం సంప్రాప్త దుఃఖ సదసర్ప సమాకులస్య దీనస్య దేవ కృపణా పదమాగతస్య లక్ష్మీ నరసింహ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం సంసార సాగర విశాల కరాల కాల నక్షగ్రహ గ్రసన నిగ్రహ విగ్రహస్య వ్యగ్రస్య రగరసన నిర్మితస్య పీడితస్య లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం నరసింహాయదం నమః. ఓం సంసార వృక్ష మఘబీజమనంత కర్మ శాఖా శతం కర్ణ పత్రమనంగ పుష్పం ఆరుహ దుఃఖ ఫలితం పతతోదయాల లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం సంసార సర్ప ఘనవక్ర భయగ్ర తీవ్రో దంష్టాకరాల విషదగ్ధ వినష్ట మూర్తి నాగారి వాహన సుధాబ్ద నివాస శౌరే లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం సంసార దావ దహనాతుర భీరరోరు జాలావలి విరతి దగ్ధ తనోరుహస్య తత్పాద పద్మ సరోశీర శరణాగతస్య లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం సంసార జాలపతితస్య జగన్నివాస సభ్యేంద్రియార్థ వరిసార్థ జజోపమస్య ప్రత్ఖండిత ప్రచుర తాలుకమస్తకస్య లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం సంసార భీకర కరీంద్ర కరాధిఘాత నిష్పిష్ట మర్మ వపుసో సకలార్తినాశ ప్రాణభయాల భవభీతి సమాకులస్య లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం అంధస్య హృద వివేక మహాధనస్య చోరో ప్రభో బలిభిరింద్రియ నామధేయై మోహందకూప కుహరే వినిపాతితస్య లక్ష్మీ నరసింహ మమ దేహి కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం లక్ష్మీపతే కమలనాభ సురేశ విష్ణు వైకుంఠ కృష్ణ మోధుసూదన పుష్కరాక్ష బ్రహ్మణ కేశవ జనార్దన వాసుదేవ దేవేశ దేహి కృపణస్థ కరావలంబం స్వాహాయదం లక్ష్మీ నరసింహాయదం నమః. ఓం జన్మాయ అర్జిత బభు ప్రజర ప్రవాహ మగ్నర్థమత్ర నిబహోరు కరావలంబం లక్ష్మీ నృసింహ చరణాబ్జ మధువ్రతేన తత్రం కృతం సుఖకరం భవి శంకరేణ స్వాహా ఇదం లక్ష్మీ నరసింహాయదం నమః. ఓం భూ స్వాహా ఇదం విష్ణవేదం నమః. ఓం భువ స్వాహా ఇదం అచ్యుతాయదం నమః. ఓం స స్వాహా ఇదం నారాయణదం నమః. ఓం భూర్భువ స స్వాహా ఇదం అనంతాయదం నమః. এটা কিছু দে রে, এটা দে, এটা এটা দি হবে না কিছু না। హరే కృష్ణ. అత షట్టయన హోమ. హరి ఓం. ఓం గోవింద గోవింద గోవింద. ఓం తత్సతద్ బ్రహ్మణ అద్య బ్రాహ్మణ మాసే గౌరపక్షే పంచమి తిథౌ శ్రీ మహానరసింహ హోమం కర్మణి యత్కించిద్ వైగుణం జాతం తద్దోష ప్రసమానస్య శ్రీకృష్ణ స్మరణ పూర్వకం షట్టయన హోమం వయం కరిష్యామహే. ఓం తద్విష్ణో పరమం పదజ్ఞం సదా పశ్యంతి సూరయः దివీవ చక్షురాదతం తద్విప్రాసు విపన్నవ యాఘ్రిభాగం సమింధతే విష్ణుర్యత్ పరమం పదం. সেটাই কইছিলাম, বেশি নড়লেই পড়ে যাবে না। এই যে একটা খুলে নড়লেই পড়ে যাবে। বেশি। বাবা বলে যাও না, যাও। পা গেলে হ্যাঁ। ఓం మిథునామగ్నిహ గచ్చగ్నిత్తం మిథునామాసి శ్రీ విష్ణుస్తేజ ఏవాయం। ओम कृष्ण वै सच्चिदानंद घनः कृष्ण आदि पुरुषः कृष्ण पुरुषोत्तमः कृष्णः वो कर्मादिमूलं कृष्णः सर्वकार्यः कृष्णता कृष्णनादिस्तस्मिन् यन्मङ्गलं तन्नवते कृष्णो परमं पदज्ञं सदा पश्यन्ति सूरयः दिवीव चक्षुराग दिवीव चक्षुरादतं तद्विप्रा सम्पन्नव याग्रिभागं समिन्दते विष्णुर्यत् परमं पदम्। एष दीपं विधुनामग्ने नमः। इदं सर्वं विधुनामग्ने नमः। হাওয়াই তো আসে না এদিকে। চলো। হ্যাঁ। হ্যালো। ওই আসছে কই? কার মোবাইল? জগন্নাথের। আর এটা আয়। ॐ भुः स्वाहा इदं विष्णुवेदं नमः। ॐ भुवः स्वाहा इदमच्युताय इदं नमः। ॐ स स्वाहा इदं नारायणदं नमः। ॐ भूर्भुवः स स्वाहा इदं अनन्ताय। ফ্যান দিয়ে ঘুরাই দে, চোখ জ্বলতেছে। ফ্যান ঘুরাই দে, ওই তো ঘুরাই দে, চোখ জ্বলতেছে। বন্ধ করে দিয়ে। হ্যাঁ। ॐ पाहिनच्युतेन से स्वाहा इदं विष्णुवेदं नमः। ॐ पाहिनो विश्ववेदसे स्वाहा इदं विष्णुवेदं नमः। ॐ यज्ञं पाहि हरेर्विभो स्वाहा इदं विष्णुवेदं नमः। ॐ सर्वं पाहि श्रियपते स्वाहा इदं विष्णुवेदं नमः। ॐ पाहिनोऽनन्तैकया पाहि उत द्वितीयया पाहि उज्जं तृतीयया पाहि गिर्विश्चतस्रभिर्विष्णु स्वाहा इदं विष्णुवेदं नमः। ॐ पुनर्ऊर्जा निवर्तस्य पुनर्विष्णुर्सायुष पुनर्न पाहि गंहासः स्वाहा इदं विष्णुवेदं नमः। ॐ सहरय्या निवर्तस्य विष्णुबिम्बस्य धाराय विश्वस्न विश्वतस्परि स्वाहा इदं विष्णुवेदं नमः। ॐ अज्ञात यदनाज्ञात यज्ञस्य क्रियते मिथो विष्णु तदस्य कल्पयत्तज्ञं हिवित्थ यथा तथं स्वाहा इदं विष्णुवेदं नमः। ॐ प्रजापते विष्णो नत्तदेतानन्नो विश्वा जातानि परिता बभूव यत्कामस्ते जुहुमस्तन्नो अस्तु वयज्ञं श्यामपतयोरयीणां स्वाहा इदं विष्णुवेदं नमः। ॐ भुः स्वाहा इदं विष्णुवेदं नमः। ॐ भुवः स्वाहा इदमच्युताय इदं नमः। ॐ स स्वाहा इदं नारायणदं नमः। ॐ भूर्भुवः स स्वाहा। আসবে না। अथ वैष्णव होम। हरिः ॐ। ॐ अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः स्वाहा। इदं गुरवेदं नमः। ॐ श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपकदा मह्यं ददाति स्वपदान्तिकं स्वाहा। इदं व्यासाचर्यायं नमः। ॐ वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश्च श्रीरूपं सग्रजातं सहगरघुनाथं नितं तं सजीवं श्रद्धयितं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादं सहगणलिता श्रीशखण्डितंश्च स्वाहा। इदं गुरुगुरं राधाकृष्ण सर्ववैष्णवतत्त्वभिदं नमः। ॐ नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताका स्वामिनिति नामिने स्वाहा। इदं गुरुवेदं नमः। ॐ नमो आचार्यपादाय निताय कृपाप्रदायिने गौरकथाधामदाय नगरग्रामतारिणे स्वाहा। इदं गुरुवेदं नमः। ॐ नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिचारु स्वामिनिति नामिने स्वाहा। इदं गुरुवेदं नमः। ॐ स्निग्धचेत सुप्रणेत वाग्मिनं तरसाप्लुतं प्रभुपादगतप्राणा नौमि भक्तिचारुपदं स्वाहा। इदं गुरुवेदं नमः। ॐ नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। स्वाहा। इदं संस्थापकचर्यायुधं नमः। ॐ नमस्ते सारस्वतदेवे गौरवाणि प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदशतारिणे स्वाहा। इदं संस्थापकचर्यायुधं नमः। ॐ नमो ॐ विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिसिद्धान्त सरस्वती इति नामिने स्वाहा। इदं परं गुरुविदं नमः। ॐ श्रीवार्षभानवि देवी दयिताय कृपाद्धये कृष्ण संबंध विज्ञान दायिने प्रभवे नमः स्वाहा। इदं परं गुरुवेदं नमः। ॐ माधुर्योज्ज्वल प्रेमाड्ड श्रीरूपानुग भक्तिदं श्री गौरव करुणाशक्ति विग्रहाय नमस्तुते स्वाहा। इदं परं गुरुविदं नमः। ॐ नमस्ते गौरवाणि सुमूर्तये दिनतारिणे रूपानुगविरुद्धापा सिद्धान्त धन्तहारिणे स्वाहा। इदं परं गुरुविदं नमः। ॐ नमो गौरकिशराय साक्षात् वैराग्यमूर्तये विप्रलम्बन सम्बोधे।